ते सदा तेन सहस्रदारेण पावमान्यः पनन्तु मां राजावत्यं पवित्रं कृतोद्यामगुं हिरण्मयं तेन ब्रह्मविदः ऋतं ब्रह्म मुनीमहे इन्द्रस्य नीते सह मा पुनातो सोमस्यावरणः समेत्याः राजा आवमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु ॐ भूमिर्भूम्नाद्योर्वरिणा अन्तरिक्षं महित्वा स्वस्तेते अग्निमन्नादमन्नाद्यायादते आयङ्गो विष्णुरक्रमेदसनन्मातरं पुनः पितरं च प्रयं स्तुवः त्रिगुं दद्धामविराजदिवाङ्गाय सृष्टये प्रत्यस्य वहत्युभिः अस्य प्राणादपानाविद्यन्ततिरोचना लक्षन्महिषस्तुवः यत्त्वा आकृभ्यः परोपममन्युराधवच्च यत्ते मन्यपराभ्यस्य पृथिवे मनसस्वते आदित्या विश्वे तद्देवावसवस्य समाभरन् मेदिने देवे वसुन्धरा स्यात् वसुधा देवी वासवीः ब्रह्मवर्चसवितृणान् स्तोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रचोदरी सदने सत्यायने सीधा समुद्रवती सावित्री अनादेवी मक्षङ्गी महोदरणे महोत्सतिष्ठतो शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्ने व्यापने सरसिजः वायुमती जलधयिनी स्वयं दारायापत्यन्तोपरिवेदिनी शोभरितत्सङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा।